भक्ति योग नाम को द्वादशो अध्याय आरभ्यते। अर्जुन उवाच एवं सतत युक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। श्री भगवान उवाच मय्या वेश्य मनो ये मां नित्य युक्ता उपासते श्रद्धया परयो वेता ते मे युक्ततमा मताः। ये त्वक्षरम निर्देशम् अव्यक्तम् पर्युपासते सर्वत्र गमचिन्त्यम् च कोटस्थमचलम् ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव सर्वभूतहितेरताः क्लेशो निकटरस्तेषाम् अव्यक्ता सक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहबद्धिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धरता मृत्यु संसार सागरात् भवामि न चरित्वार्थ मय्या वेशित चेतसाम् मय्येव मन आधत्वा मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत पूर्वं न संशयः। अत चित्तं समाधातुं न शक्नोसि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छास्तुं धनञ्जयः। अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्यसि। अथेतव्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्म फलत्यागम् ततः कुर्यतात्मवान्। श्रेयो हि ज्ञानमभ्यासान् ज्ञानाध्यानम् विशिष्यते ज्ञानात् कर्म फलत्याग त्यागाच्छान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानाम् नेत्रः करुण एव च निर्ममो निरहङ्कारः सम्मदुःखसुखक्षमिः सन्तुष्ट सततम् योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षामर्षद्वयोद्वेगैर्मुक्तो यः स च मे प्रियः। अनपेक्षा सुचिरदक्ष उदासेनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यस्य मे प्रियः। तमः शत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुख दुःखेषु समसङ्ग विवर्जितः तुल्य निन्दा सुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेत स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदम् यथोक्तम् पर्युपासते तदधानाम् मत्परमाम् भक्तास्ते सेव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशो अध्यायः। श्रीनारायणार्पणमस्तु। हरिः ॐ। अथ क्षेत्र क्षेत्रज्ञ विभाग योग नामक त्रयोदशोऽध्यायः आरभ्यते। श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभ्युदीयते एतद्यो वेत्ति तं प्राहो क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्र क्षेत्रज्ञयोर्ज्ञानम् यत्र ज्ञानम् मतम् मम तच्छेत्रम् यच्च यादृक्च यद्विकारे यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणो। ऋषिभिर्बहुधा गीतम्
छंदो भिर्विविधै पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितै महाभूतान्यहङ्कारो बुद्धिरव्युक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं सङ्घातश्चेतना धृतिः एतच्छेत्रं समासेन स्वविकारमुदाहृतम् अमानित्वमतं विद्वम् अहिंसां शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यं मनहङ्कार एव च जन्म मृत्यु जरा व्याधे दुःख दोषानुदर्शनम् असक्तिरद्रभ्यस्वङ्ग पुत्रदार गृहादिशो नित्यं च समचित्तत्वा मिष्टानिष्टोपपत्तिषु मयि चानन्य योगेन भक्तिरव्य विचारिणे विविक्तदेश सेवित्वं मृतेर्जन संसति अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत्र वक्ष्यामि यज्ञात्वा प्रथमश्नुते अनादिवत् परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्यतिष्ठति सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तं सर्वदृक्चैव निर्गुणं गुणमुक्ति च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तत् विज्ञेयं दूरस्थं चान्तके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतवर्तेत्य तज्ज्ञेयं ग्रसिष्णो प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मदभर्ता एतद् विज्ञाय मदभावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसो उपदष्टानुबन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्त श्रुत्वा निद्य उपासते तेऽपि चापि तरन्येव मृत्यं सतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धे परदर्शः समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनश्यन्तं य पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमेश्वरम् न हिन्यस्तात्मनात्मानं ततो याति परं गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तथा अनादित्वा निर्गुणत्वात् परमात्माव्यमव्यय शरीरस्थोऽपि कौन्तेय्य न करोति न लिप्यते यथा सर्वगतम् सौक्ष्म्यात् दाकाशम् नोपलिप्यते सर्वत्रावस्थितो देहे
तथात्मानो पलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्रे तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेव अन्तरं ज्ञानचक्षुषा रोत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः श्रीनारायणार्पणमस्तु।